बप्पा मोरिया रे बप्पा मोरिया रे सुमुखस्य एकदन्तस्य कपिलो गजकर्णक लम्बोदरस्य विकटो दीघ्ननासो विनायक धूम्रकेतु गणाध्यक्षो बालचन्द्रो द्वादशैतानि नामानि जपते तुल्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेशैव विघ्नः तस्य न जायते। शुक्राम्बरधरं देवं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूज्यतो यः सर्वविघ्नहरस्तमये गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः। त्वदेव जयनं सुदिनं तदेव चन्द्रवन्तदेव विद्याबलं देवबलतदेव लक्ष्मीपते युगं स्मरामि लाभस्तेषां जयस्तेषां भूतस्तेषां पराजय येषामिन्द्रवरदश्यामो हृदयस्थो जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवानीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां योगक्षेमं वहाम्यहम्। श्रीदेह सकल कल्याणं भाजनं यत्र जायते पुरुषं तन्मजं वज्रामि शरणं हरिं। सर्वेश्वरकारेषु तये श्रीमुनेश्वरा देवादिसन्तु नः सेव्यं ब्रह्मेशान जनार्दना विश्वेशवं माधवं दण्डपाणिं च भैरवं वन्दे काशीगुहां गङ्गां भवानीं मणिकर्णिका। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे